निरंजनोसि संसार माया परिवर्जितोसि संसार स्वप्नं त्यज मोहनिद्रं मदालसोल्लापनुवाच पुत्रं शुद्धोसि रेता तनतेस्ति नाम कृतं हि ते कल्पनयाधुनैव पञ्चात्मकं देहमिदं नतेस्ति नैवास्य त्वं रोदिषि कस्य हेतु न वा भवान् रोदिति विश्वजन्मा शब्दोय मायाद्य महिषसूनु विकल्प्यमाना विविधैर्गुणैस्ते गुणाश्च भवता सकलेन्द्रियेषु भूतानि भूतैः परिदुर्बलानि वृद्धिं समायान्ति यथेह पुंसः अन्नाम्बुपानादिभिरेव तस्मात् न तेऽसि वृद्धिर्न च तेऽस्ति हानि त्वं कञ्चुकेशीर्यमाणे निजोऽस्मिन् तस्मिन् देहे मूढतां मा व्रजेथ शुभाशुभैः कर्मभिर्देहमेतन् मदादिभिः कञ्चुकस्तेऽपि नद्ध तातेति किञ्चित् तनयेति किञ्चित् अम्बेति किञ्चित् धैतेति किञ्चित् ममेति किञ्चिन्नमनेति किञ्चित् त्वं भूतसङ्घं बहुमालपेता दुःखानि दुःखोपशमाय भोगान् सुखाय जानाति विमूढचेता तान्येव दुःखानि पुनः सुखानि जानाति विद्वान् विमूढचेता यानम् जाग्रतो दूरमुदैति दैवन्ततु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति वितथेषु धीराः यत पूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन्नृचः सामयजूगुंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंगश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु
सुषारथिरश्वानि वयन् मनुष्याने नियतेभिशुभिर्वाजिन इव हृत्प्रतिष्ठं यदचिरञ्जविष्ठम् तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथेषु धीरा आह यत पूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन्नृचः सामयजूगुंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंगिश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु सुषारथिरश्वानि वयन्मनुष्याने नियतेभिशुभिर्वाजिन इव हृत्प्रतिष्ठं यदचिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु य इदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु ॐ ह्रीं नमः शिवाय शिवसङ्कल्पगुं हृदयाय नमः Yeah.
जाग्रतो दूरमुदैति दैवं ततु सुप्तस्य तथैवैति दूरंगमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसंकल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति वितथेषु धीराः यत पूर्वं यक्षमन्तः प्रजानाम् तन्मे मनः शिवसंकल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्योतिरन्तरमृतं प्रजासु यस्मान्नृते किञ्चन कर्म क्रियते तन्मे मनः शिवसंकल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसंकल्पमस्तु यस्मिन् ऋचः सामयजूगुंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिन् कश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसंकल्पमस्तु सुषारथिरश्वानि वयन्मनुष्यान्ने नीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठं यदचिरञ्जविष्ठं तन्मे मनः शिवसंकल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं ततु सुप्तस्य तथैवैति दूरंगमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसंकल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति वितथेषु धीराः यत पूर्वं यक्षमन्तः प्रजानान् तन्मे मनः शिवसंकल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नृते किञ्चन कर्म क्रियते तन्मे मनः शिवसंकल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसंकल्पमस्तु यस्मिन् ऋचः सामयजूगुंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिन् कश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसंकल्पमस्तु सुषारथिरश्वानि वयन्मनुष्यान्ने नीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठं यदचिरञ्जविष्ठं तन्मे मनः शिवसंकल्पमस्तु तन्मे मनः शिवसंकल्पमस्तु तन्मे मनः शिवसंकल्पमस्तु तन्मे मनः शिवसंकल्पमस्तु
इदगुं शिवसंकल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनः शिवसंकल्पमस्तु तन्मे मनः शिवसंकल्पमस्तु तन्मे मनः शिवसंकल्पमस्तु ॐ ह्रीं नमः शिवाय शिवसंकल्पगुं हृदयाय नमः यज्जाग्रतो दूरमुदैति दैवं ततु सुप्तस्य तथैवैति दूरंगमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसंकल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति वितथेषु धीराः यत पूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसंकल्पमस्तु यत् प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नृते किञ्चन कर्म क्रियते तन्मे मनः शिवसंकल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसंकल्पमस्तु यस्मिन्नृचः सामयजूगुंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंगश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसंकल्पमस्तु तुषारथिरश्वानि वयन्मनुष्यान्ने नीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठं यदचिरञ्जविष्ठं तन्मे मनः शिवसंकल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं ततु सुप्तस्य तथैवैति दूरंगमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसंकल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथेषु धीराः यत पूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसंकल्पमस्तु
यत् प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम् येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन्नृचः समयजूगुंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंगिश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु सुषारथिरश्वानिव यन्मनुष्यान्ने